तर्कप्रवेश आंशिकपरीक्षार्थं प्रश्नोत्तराभ्यासः अनुवर्तते। प्रथमः प्रश्नः, सम्बन्धो नाम कः? उत्तरं, विशिष्टबुद्धिनियामकः सम्बन्धः। यथा संयोगः विशेष्यविशेषणयोः गोपदण्डयोः दण्डे गोपः इति विशिष्टबुद्धिं नियमयति। समवायः उत्पलनैल्ययोः उत्पले नैल्यम् इति विशिष्टप्रतीतिं नियमयति। सोऽयं सम्बन्धः वृत्तिनियामकः वृत्त्यनियामकः चेति द्विविधः। वृत्तिनियामकाः सम्बन्धाः के? संयोगः, समवायः, कालिकविशेषणता, दैशिकविशेषणता, स्वरूपं, पर्याप्तिश्चेति षोडा वृत्तिनियामकः सम्बन्धः। संयोगः कयोः भवति? सोदाहरणं दर्शयत। संयोगः द्रव्ययोः एव भवति। यथा स्थाल्यां तण्डुलः इति प्रतीतौ तण्डुलः विशेष्यः, स्थाली विशेषणं। विशेषणस्य स्थाल्याः विशेष्ये तण्डुले संयोगः सम्बन्धः। समवायः कयोः सम्बन्धः? सोदाहरणं दर्शयत। समवायसम्बन्धः अयुतसिद्धयोरेव भवति। तद्यथा चम्पके सौरभम् इति प्रतीतौ सौरभं विशेष्यं गुणः, चम्पकं विशेषणं गुणी, तयोः गुणगुणिनोः समवायः सम्बन्धः भासते। कालिकविशेषणतासम्बन्धः कयोः भवति? सोदाहरणं दर्शयत। कालिकविशेषणता कालतदन्यपदार्थयोः एव भवति। तद्यथा पूर्णिमायां समुद्रवृद्धिः इति प्रतीतौ समुद्रवृद्धिः विशेष्या, पूर्णिमा कालविशेषः विशेषणं। विशेषणस्य कालस्य पूर्णिमायाः विशेष्ये समुद्रौ कालिकविशेषणतासम्बन्धः भासते। दैशिकविशेषणता कयोः भवति? सोदाहरणं दर्शयत। दैशिकविशेषणता दिक् तदन्यपदार्थयोः भवति। यथा उदीच्यां हिमालयः इति ज्ञाने विशेष्यः हिमालयः, विशेषणम् उदीची दिक्। विशेषणस्य उदीच्याः विशेष्ये हिमालये दैशिकविशेषणतासम्बन्धः विषयीक्रियते। स्वरूपं कयोः सम्बन्धः? सोदाहरणं दर्शयत। अभाव अधिकरणयोः एव स्वरूपसम्बन्धः। यथा निस्सारं जल्पितम् इति बुद्धौ जल्पनं विशेष्यं, निस्सारत्वं नाम साररहितत्वं, साराभावः विशेषणं। विशेषणस्य निस्सारत्वस्य अभावस्य विशेष्ये जल्पने अधिकरणे स्वरूपसम्बन्धः भासते। पर्याप्तिः कयोः सम्बन्धः भवति? सोदाहरणं दर्शयत। व्यासज्यवृत्तिधर्म तदाश्रययोः एव सम्बन्धः पर्याप्तिः। यथा पञ्चफलानि इति प्रतीतौ फलानि विशेष्यं, पञ्चत्वसङ्ख्या व्यासज्यवृत्तिधर्मः विशेषणं। विशेषणस्य पञ्चत्वसङ्ख्यायाः विशेष्ये फलेषु पर्याप्तिः सम्बन्धः विषयीक्रियते। वृत्त्यनियामकसम्बन्धः कतिविधः? सोदाहरणं दर्शयत। वृत्त्यनियामकः सम्बन्धः द्विविधः, अभेदः भेदश्चेति। आद्यो यथा पुष्पं गन्धवत् इति प्रतीतौ पुष्पं विशेष्यं, गन्धवत् विशेषणं। तयोः विशेष्यविशेषणयोः अभेदः सम्बन्धः स्वीक्रियते। अभेदातिरिक्तः स्वस्वामिभाव, विषयविषयीभाव, प्रतियोग्यनुयोगिभाव, कार्यकारणभावादिः सम्बन्धः सर्वोऽपि भेदसम्बन्धः इति व्यपदिश्यते। यथा चैत्रस्य पुस्तकम् इति प्रतीतौ विशेष्यं पुस्तकं, विशेषणं चैत्रः। विशेषणस्य चैत्रस्य विशेष्ये पुस्तके स्वत्वं सम्बन्धः भासते। भेदसम्बन्धस्य द्वैविध्यं दर्शयत। भेदसम्बन्धः द्विविधः, साक्षात्सम्बन्धः, परम्परासम्बन्धः इति। स्वस्वामिभावसम्बन्धम् उदाहरत। राज्ञः पुरुषः इति प्रतीतौ पुरुषः विशेष्यः, राजा विशेषणं। विशेषणस्य राज्ञः विशेष्ये पुरुषे स्वत्वं सम्बन्धः भासते। कोसलानां राजा इति प्रतीतौ कोसलदेशः विशेषणं, राजा विशेष्यः। विशेषणस्य कोसलदेशस्य विशेष्ये राज्ञी स्वामित्वं सम्बन्धः विषयीक्रियते। विषयविषयीभावसम्बन्धस्य उदाहरणं दर्शयत। अभिलषितं फलम् इति प्रतीतौ फलं विशेष्यम्, अभिलाषः विशेषणं। विशेषणस्य अभिलाषस्य विशेष्ये फले विषयत्वं सम्बन्धः भासते। अभिलाषः नाम इच्छा, इच्छायाः विषयः फलम्, अतः विषयत्वं सम्बन्धः। भगवती श्रद्धा इति बुद्धौ विशेष्या श्रद्धा,
विशेषणं भगवान्। विशेषणस्य भगवतः विशेष्यायां श्रद्धायां विषयित्वं सम्बन्धः भासते। अवयव अवयविभावसम्बन्धम् उदाहरत। गोः पुच्छम् इति बुद्धौ विशेष्यं पुच्छं, गौः विशेषणं। विशेषणस्य गोः विशेष्ये पुच्छे अवयवत्वं सम्बन्धः भासते। मांसमयं शरीरम् इति प्रतीतौ विशेष्यं शरीरं, विशेषणं मांसम्। विशेषणस्य मांसस्य विशेष्ये शरीरे अवयवित्वं सम्बन्धः भासते। प्रतियोगी अनुयोगी भावः कतिविधः दर्शयत। प्रतियोगी अनुयोगी भावः द्विविधः, अभावीयः संसर्गीयश्चेति। अभावीयं प्रतियोगी अनुयोगी भावं सोदाहरणं दर्शयत। अभावीयः प्रतियोगी अनुयोगी भावः यथा अवसितः कोलाहलः इति प्रतीतौ विशेष्यः कोलाहलः, विशेषणम् अवसानं नाम ध्वंसः। विशेषणस्य ध्वंसस्य विशेष्ये कोलाहले प्रतियोगित्वसंसर्गः भासते। विघ्नस्य नाशः इति प्रतीतौ नाशः विशेष्यः, विघ्नः विशेषणं। विशेषणस्य विघ्नस्य विशेष्ये नाशे अनुयोगित्वसंसर्गः भासते। संसर्गीयं प्रतियोग्यनुयोगी भावं सोदाहरणं दर्शयत। जलसंयोगी कुम्भ इति प्रतीतौ कुम्भः विशेष्यः, संयोगः विशेषणं। विशेष्ये कुम्भे विशेषणस्य संयोगस्य अनुयोगित्वं सम्बन्धः भासते। दुग्धे संयुक्ता शर्करा इति प्रतीतौ शर्करा विशेष्या, संयोगः विशेषणं। विशेष्ये शर्करायां विशेषणस्य संयोगस्य प्रतियोगित्वं सम्बन्धः भासते। अवच्छेद्य अवच्छेदकभावसम्बन्धम् उदाहरत। वीणाशब्दः इति प्रतीतौ शब्दः विशेष्यः, वीणा विशेषणं। विशेषणस्य वीणायाः विशेष्ये शब्दे अवच्छेद्यत्वं सम्बन्धः भासते। ततश्च वीणायाः अवच्छेदकत्वं लभ्यते, येन अवच्छिद्यते तदवच्छेदकम् इति नियमात्। निनादितं वनम् इति प्रतीतौ वनं विशेष्यं, निनादः शब्दः विशेषणं। विशेष्ये वने विशेषणस्य निनादस्य अवच्छेदकत्वं सम्बन्धः भासते। एवमेव ध्वनितं भवनम् इत्यत्र। कार्यकारणभावसम्बन्धम् उदाहरत। भोजनेन तृप्तिः इति ज्ञाने तृप्तिः विशेष्या, भोजनं विशेषणं। विशेषणस्य भोजनस्य विशेष्ये तृप्तौ कार्यत्वं सम्बन्धः भासते। वातशमनाय तैलम् इति ज्ञाने तैलं विशेष्यं, वातशमनं विशेषणं। विशेषणस्य वातशमनस्य विशेष्ये तैले कारणत्वं सम्बन्धः विषयीक्रियते। प्रयोज्यप्रयोजकभावसम्बन्धम् उदाहरत। काशीमरणात् मुक्तिः इति प्रतीतौ विशेष्या मुक्तिः, काशीमरणं विशेषणं। विशेषणस्य काशीमरणस्य विशेष्ये मुक्तौ प्रयोज्यत्वं सम्बन्धः भासते। सुभिक्षाय सुवृष्टिः इति बुद्धौ सुवृष्टिः विशेष्या, सुभिक्षं विशेषणं। विशेषणस्य सुभिक्षस्य विशेष्ये सुवृष्टौ प्रयोजकत्वसम्बन्धः विषयीक्रियते। नाश्यनाशकभावसम्बन्धम् उदाहरत। वाताय मधुराम्ललवणाः इति प्रतीतौ विशेष्ये मधुराम्ललवणेषु विशेषणस्य वातस्य नाशकत्वं सम्बन्धः। वातः नाश्यः, मधुराम्ललवणाः नाशकाः। एवमेव मशकाय धूमः इति प्रतीतौ धूमः विशेष्यः, मशकः विशेषणं। विशेष्ये धूमे विशेषणस्य मशकस्य नाशकत्वं सम्बन्धः। निरूप्यनिरूपकभावः कयोः सम्बन्धः भवति? सोदाहरणं दर्शयत। परस्परसाकाङ्क्षयोः सामान्यधर्मयोः सम्बन्धः भवति निरूप्यनिरूपकभावः इति। यथा गुरुत्वशिष्यत्वयोः, पितृत्वपुत्रत्वयोः, स्वत्वस्वामित्वयोः, कार्यत्वकारणत्वयोः, वाच्यत्ववाचकत्वयोः, प्रतियोगित्व अनुयोगित्वयोः, आधारता आधेयतयोः, व्याप्यता व्यापकतयोः, प्रकृतित्वप्रत्ययत्वयोः, प्रयोज्यता प्रयोजकतयोः, विशेष्यता प्रकारतयोः च। कृष्णस्य गुरुः सान्दीपनिः इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। कृष्णस्य गुरुः सान्दीपनिः इति प्रतीतौ सान्दीपनिः विशेष्यः, तत्र गुरुत्वं विशेषणं। गुरुत्वे कृष्णः विशेषणं। गुरुत्वे कृष्णस्य निरूपितत्वसम्बन्धः।
निरूप्यत्वं भासते। कृष्णे गुरुत्वस्य निरूपकत्वसम्बन्धः भासते, येन निरूप्यते स निरूपकः इति नियमः। सान्दीपनेः गुरुत्वं कृष्णेन निरूप्यते, अतः कृष्णः सान्दीपनीगतगुरुत्वस्य निरूपको भवति। शिष्यनिरूपितं गुरुत्वं गुरुत्वनिरूपकः शिष्यः इति यावत्। सान्दीपनिः गुरुः, कृष्णः शिष्यः। सान्दीपनिनिष्ठं गुरुत्वं, कृष्णनिष्ठं शिष्यत्वं। कृष्णनिष्ठशिष्यत्वनिरूपितं सान्दीपनिनिष्ठगुरुत्वं, सान्दीपनिनिष्ठगुरुत्वनिरूपितं कृष्णनिष्ठशिष्यत्वम् इति निष्कर्षः। द्रोणस्य शिष्यः अर्जुनः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। द्रोणस्य शिष्यः अर्जुनः इति प्रतीतो अर्जुनः विशेष्यः, तत्र शिष्यत्वं विशेषणं, शिष्यत्वे विशेषणं द्रोणः। शिष्यत्वे द्रोणस्य निरूपितत्वसम्बन्धः भासते, द्रोणे शिष्यत्वस्य निरूपकत्वसम्बन्धः भासते, येन निरूप्यते स निरूपकः इति नियमः। अर्जुनस्य शिष्यत्वं द्रोणेन निरूप्यते, अतः द्रोणः अर्जुनगतशिष्यत्वस्य निरूपकः भवति। गुरुनिरूपितं शिष्यत्वं शिष्यत्वनिरूपकः गुरुः इति यावत्। रामस्य पिता दशरथः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। रामस्य पिता दशरथः इति प्रतीतो दशरथः विशेष्यः, तत्र पितृत्वं विशेषणं, पितृत्वे रामः विशेषणं। पितृत्वे रामस्य निरूपितत्वसम्बन्धः निरूप्यत्वं भासते, रामे पितृत्वस्य निरूपकत्वसम्बन्धः भासते, येन निरूप्यते स निरूपकः इति नियमः। दशरथस्य पितृत्वं रामेण निरूप्यते, अतः रामः दशरथगतपितृत्वस्य निरूपको भवति। पुत्रनिरूपितं पितृत्वं पितृत्वनिरूपकः पुत्रः इति यावत्। दशरथः पिता, रामः पुत्रः। दशरथनिष्ठं पितृत्वं, रामनिष्ठं पुत्रत्वम्। इत्थञ्च दशरथनिष्ठपितृत्वनिरूपितं रामनिष्ठपुत्रत्वं, रामनिष्ठपुत्रत्वनिरूपितं दशरथनिष्ठपितृत्वम् इति निष्कर्षः। एवं मातृत्वपुत्रत्वयोरपि निरूप्यनिरूपकभावो भवति। भीष्मस्य माता गङ्गा, देवहूत्याः पुत्रः कपिलः इत्यादौ। अर्जुनस्य पुत्रः अभिमन्युः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। अर्जुनस्य पुत्रः अभिमन्युः इति प्रतीतो अभिमन्युः विशेष्यः, तत्र पुत्रत्वं विशेषणं, पुत्रत्वे अर्जुनः विशेषणं। पुत्रत्वे अर्जुनस्य निरूपितत्वसम्बन्धः भासते, अर्जुने पुत्रत्वस्य निरूपकत्वसम्बन्धः भासते, येन निरूप्यते स निरूपकः इति नियमः। अभिमन्योः पुत्रत्वम् अर्जुनेन निरूप्यते, अतः अर्जुनः अभिमन्युगतपुत्रत्वस्य निरूपकः भवति। पितृनिरूपितं पुत्रत्वं पुत्रत्वनिरूपकः पिता इति यावत्। हनुमतः स्वामी रामचन्द्रः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। हनुमतः स्वामी रामचन्द्रः इति प्रतीतो रामचन्द्रः विशेष्यः, तत्र स्वामित्वं विशेषणं, स्वामित्वे हनुमान् विशेषणं। स्वामित्वे हनुमतः निरूपितत्वसम्बन्धः निरूप्यत्वं प्रतीयते, हनुमते स्वामित्वस्य निरूपकत्वसम्बन्धः भासते, येन निरूप्यते स निरूपकः इति नियमः। रामचन्द्रस्य स्वामित्वं हनुमता निरूप्यते, अतः हनुमान् रामचन्द्रगतस्वामित्वस्य निरूपको भवति। स्वनिरूपितं स्वामित्वं स्वामित्वनिरूपकं स्वम् इति यावत्। रामचन्द्रः स्वामी, हनुमान् स्वम्। रामचन्द्रनिष्ठं स्वामित्वं, हनुमन्निष्ठं स्वत्वम्। इत्थञ्च रामचन्द्रनिष्ठस्वामित्वनिरूपितं हनुमन्निष्ठस्वत्वं, हनुमन्निष्ठस्वत्वनिरूपितं रामचन्द्रनिष्ठस्वामित्वम् इति निष्कर्षः। वसिष्ठस्य स्वं नन्दिनी इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। वसिष्ठस्य स्वं नन्दिनी इति प्रतीतौ नन्दिनी विशेष्या, तत्र स्वत्वं विशेषणं, स्वत्वे वसिष्ठः विशेषणं। स्वत्वे वसिष्ठस्य निरूपितत्वसम्बन्धः भासते, वसिष्ठे स्वत्वस्य निरूपकत्वसम्बन्धः भासते, येन निरूप्यते स निरूपकः इति नियमः। नन्दिन्याः स्वत्वं वसिष्ठेन निरूप्यते, अतः वसिष्ठः नन्दिनीनिष्ठस्वत्वस्य निरूपकः भवति। स्वामिनिरूपितं स्वत्वं स्वत्वनिरूपकः स्वामी इति यावत्। क्षत्रिये समवेतं शौर्यम् इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। क्षत्रिये समवेतं शौर्यम् इति प्रतीतो शौर्यं विशेष्यं,
तत्र समवेतत्वं नाम समवायप्रतियोगित्वं विशेषणं। समवायप्रतियोगित्वे क्षत्रियः विशेषणं। समवायप्रतियोगित्वे क्षत्रियस्य निरूपितत्वसम्बन्धः भासते। क्षत्रिये समवायप्रतियोगित्वस्य निरूपकत्वसम्बन्धः भासते। येन निरूप्यते स निरूपकः इति नियमः। शौर्यस्य समवायप्रतियोगित्वं क्षत्रियेण निरूप्यते, अतः क्षत्रियः समवायप्रतियोगित्वस्य निरूपको भवति। अनुयोगिनिरूपिता प्रतियोगिता, प्रतियोगितानिरूपकः अनुयोगी इति यावत्। शौर्यं समवायप्रतियोगी, क्षत्रियः समवाय अनुयोगी। शौर्यनिष्ठसमवायप्रतियोगित्वं, क्षत्रियनिष्ठसमवाय अनुयोगित्वं। शौर्यनिष्ठसमवायप्रतियोगित्वनिरूपितं क्षत्रियनिष्ठसमवाय अनुयोगित्वं, क्षत्रियनिष्ठसमवाय अनुयोगित्वनिरूपितं शौर्यनिष्ठसमवायप्रतियोगित्वम्। गन्धस्य समवायि पुष्पम् इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। गन्धस्य समवायि पुष्पम् इति प्रतीतौ पुष्पं विशेष्यं, तत्र समवायित्वं, समवाय अनुयोगित्वं विशेषणं। समवाय अनुयोगित्वे गन्धः विशेषणं। समवाय अनुयोगित्वे गन्धस्य निरूपितत्वसम्बन्धः भासते। गन्धे समवाय अनुयोगित्वस्य निरूपकत्वसम्बन्धः भासते। येन निरूप्यते स निरूपकः इति नियमः। पुष्पस्य समवाय अनुयोगित्वं गन्धेन निरूप्यते, अतः गन्धः पुष्पगतसमवाय अनुयोगित्वस्य निरूपकः भवति। प्रतियोगिनिरूपिता अनुयोगिता, अनुयोगितानिरूपकः प्रतियोगी। मरुषुजलस्य अभावः इति प्रतीतौ विशेषविशेषणभावं दर्शयत। मरुषुजलस्य अभावः इति प्रतीतौ अभावः विशेष्यः, तत्र जलं विशेषणम्। अभावे एव मरुः वृत्तितासम्बन्धेन विशेषणम्। अभावे जलस्य प्रतियोगितानिरूपकत्वसम्बन्धः भासते। प्रतियोगितानिरूपकः अभावः, अभावनिरूपिता प्रतियोगिता इति यावत्।